अभिवादये। अयमहमस्मि तेजः प्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। प्रधानमन्त्री मोदी विहितवान् प्रधानमन्त्र्यार्थिक परामर्शक परिषदा सह समुपवेशनम्। परिवर्तमानासु अन्ताराष्ट्रीय परिस्थितिषु मैक्रो इकोनॉमिक अर्थात् समष्टे स्वभावाम् अर्थव्यवस्थां दृढयितुं स्थितं प्रबलत्वम्। केन्द्रीय गृहमंत्री अमित शाहः अवैध प्रवेश समस्या निरसनाय कठोर व्यवहरणाय सिद्धः। तेन सीमा सुरक्षा बलस्य मुख्यालये अनुष्ठिते समुपवेशने एतस्याः समस्यायाः अपसारणाय सीमावर्ती क्षेत्रेषु वित्तीयादान प्रदानादिकं समेत्य भवन निर्माणादि विषयम् अपि वीक्षितुं सविशेषतः सन्दिष्टम्। इंडोनेशिया देशस्य विदेशमन्त्री सुगियोनो इत्यसौ भारतयात्रायाम्। अद्य भारते इंडोनेशिया संयुक्तायोग समुपवेशने गृह्णीयात् भागमसौ, यत्र वाणिज्य रक्षा सामुद्रिक सुरक्षा प्रभृति प्रकरणेषु सम्भवेत् चर्चा। पश्चिमैशिया क्षेत्रवर्ती संघर्ष स्थितिः प्रवर्तमाना। इस्राएल देशेन विहिताक्रमणे लेबनान देशस्य सेनायाः अधिकारिद्वयस्य सैनिकस्य च एकस्य मृत्युः। इस्राएल देशेन उक्तं संदिग्धक्षतिस्थितिं समीक्ष्य विहितम् अस्माभिः आक्रमणमेतदिति। अन्तराष्टादशवर्षदेशीयस्य पुरुषवर्गस्य हॉकी क्रीडा प्रतियोगितायां भारतीयदलेन अर्जिता विजयश्रीः। अन्तिमे निर्णायके च द्वन्द्वे भारतेन जापान दलं 4-1 इति गोलकान्तरालेन पराजितम्। आशीष तानि पूर्तिः इत्येतेन विहितं विशिष्टं गोलाङ्कत्रयार्जनम्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी प्रधानमन्त्र्यार्थिक परामर्शक परिषदः समुपवेशनस्य अध्यक्षतां विहितवान्। तत्र वैश्विकानिश्चितता काले भारतस्य आर्थिकवृद्धिं यथावत् स्थापयितुम् उपायेषु चर्चा अभवत्। ईज़ ऑफ लिविंग, ईज़ ऑफ डूइंग बिजनेस अर्थात् सुगमजीवनयापने सुगमव्यवसाये च परिष्करणाय अपि अनेकेषु उपायेषु चर्चा अभवत्। परिषदः सदस्यैः अधिभारतम् अधिविश्वं च पश्चिमैशियावर्ती संघर्षात् उत्पन्नानां प्रभावाणाम् अपि समीक्षा विहिता। समुपवेशने परिवर्तमानासु अन्ताराष्ट्रीय परिस्थितिषु मैक्रो इकोनॉमिक अर्थात् समष्टि स्वभावाम् अर्थव्यवस्थां दृढयितुं प्रबलत्वं स्थितम्। केन्द्रीय गृहमंत्री अमित शाहः अवैध प्रवेश समस्या निरसनाय कठोर व्यवहरणाय सर्वथा सिद्धः वर्तते। तेन सीमा सुरक्षा बलस्य मुख्यालये अनुष्ठिते ह्यस्तने समुपवेशने एतस्याः समस्यायाः अपसारणाय सीमावर्ती क्षेत्रेषु वित्तीयादान प्रदानादिकं समेत्य भवन निर्माणादि विषयम् अपि वीक्षितुं समीक्षितुं च विशेषतः सन्दिष्टम्। इंडोनेशिया देशस्य विदेशमन्त्री सुगियोनो इत्यसौ त्रिदिवसीयायै भारतयात्रायै शनिवासरे नवदिल्लीं प्राप्तः। रविवासरे अर्थात् अद्य असौ भारते इंडोनेशिया संयुक्तायोगस्य समुपवेशने भागं कुर्यात्। समुपवेशने रक्षा वाणिज्य सामुद्रिक सुरक्षा निवेश प्रभृति क्षेत्रेषु सहयोग संवर्धनं समेत्य अनेकेषु विशिष्ट प्रकरणेषु चर्चा स्यात्। विदेशमन्त्रिणः इयं यात्रा भारतम् इंडोनेशिया देशं च अन्तरा रणनीतिक प्रतिभागितायाः इतोपि दृढीकरणाय विशिष्य अवबुध्यते बुधैः। उत्तर प्रदेशस्य गोंडा जनपदे मुख्यमंत्री योगी आदित्यनाथः तत्रत्य कटरा विधानसभा क्षेत्रे 58,200 कोटि रूप्यक राशेः, कर्नैलगंज विधानसभा क्षेत्रे च 60,200 कोटि रूप्यक राशेः एवं प्रकारेण आहत्य 16,500 कोटि रूप्यक राशेः 62,200 परियोजनानां लोकार्पणं शिलान्यासं च विहितवान्। एतदवसरे असौ बालकानाम् अन्नप्राशनम् अकारयत्, विभिन्न प्रदर्शनीश्च ऐक्षत, अथ जनसभाः समबोधयत्।
तत्र तेन अभिहितं यत् द्विगुणितप्रशासनस्य शक्त्या अयोध्यानगर्यां राममन्दिरस्य भव्यं निर्माणम् अभवत्। अधुना रामभक्ताः एव अयोध्यानगरीं प्रयातुं प्रभवन्ति, न तु रामद्रोहिणः इति। राम का नाम लेने पर ही प्रतिबंध था, डंडे बरसते थे, गोलियां चलती थी। अयोध्या में भगवान राम का भक्त अयोध्या में नहीं जा सकता था। किस प्रकार की अराजकता थी। अब तो अयोध्या में राम भक्त के अलावा कोई रामद्रोही घुस ही नहीं सकता है, ऐसी व्यवस्था कर दी गई है। नागपुरे कार्यक्रम विशेषे राष्ट्रीय स्वयंसेवक संघ प्रमुखः मोहन भागवतः उक्तवान् यद् वैश्विक संघर्ष स्थितिक्रमे भारतस्य भारतीय जीवनदर्शनस्य वा अनिवार्यता परिलक्ष्यते इति। तेन उक्तं यत् समस्तमेव संसारं भारतं नवदृष्ट्या योक्तुम् अर्हति इति। तेन एतत् समेत्य पुनरपि तथ्यमेतद् विवृतं यत् संघविषये दूरादर्शनस्य अपेक्षया समीपम् आगत्य संघकार्यप्रणालीविषये सर्वैः ज्ञातव्यमिति। भारत का समय तो आ गया है, लेकिन समय आने से केवल नहीं होता, उस समय के लिए तैयार होना पड़ता है। हमारी तैयारी, सारी नियति उसके लिए रुकी है। हम तो बहुत वर्षों से कह रहे हैं, हम यानी संघ के लोग नहीं, हम भारत के लोग, भारत विश्वगुरु है, भारत विश्वगुरु बनेगा, भारत को विश्वगुरु बनाना है, हम बहुत दिनों से कह रहे हैं। तो रुके कहाँ है? रुके वहीं है, हमारी तैयारी बाकी है। भारतेन सौरोर्जा क्षमता क्षेत्रे नवीनं स्थानं स्पृष्टमस्ति। वस्तुतः प्रथमवारं भारतेन सौरोर्जा क्षमतायाः संवर्धनविषये संयुक्तराज्यामेरिकादेशः अपि पृष्ठीकृतः वर्तते। एवं गतवर्षार्थं प्रख्यापितं गतायाः सौरोर्जाक्षमतायां संवर्धनरतानां देशानां शृङ्खलायां भारतं द्वितीयस्थानान्वितं जातमस्ति। अन्ताराष्ट्रीय नवीकरणीयोर्जाभिकरणस्य नवप्रतिवेदनानुसारेण भारतं गतवर्षे इतोपि 37 गीगावाट् इति मानतः अपि अधिकसौरोर्जाक्षमतां संवर्धितवद्। अथ भारतात् पृष्ठवर्तिरूपेण संयुक्तराज्यामेरिकादेशः एतद् अवधौ एव 34 गीगावाट् इति मानं यावत् एव सौरोर्जाक्षमतावर्धनं विहितवान्। एवं प्रतिवर्षं सौरोर्जाक्षमता संवर्धन वृद्धि दृष्ट्या भारतेन द्वितीयं स्थानम् अधिगतम्। उपलब्धिः एषा ऊर्जाक्षेत्रमवलम्ब्य भारतस्य विशिष्टपदक्रमं निरूपयति इति ध्रुवम्। पश्चिम एशिया क्षेत्रवर्ती संघर्षस्थितिः प्रवर्तमाना अस्ति। इस्राएल् देशेन तावद् विहिताक्रमणे लेबनन् देशस्य सेनायाः अधिकारिद्वयस्य सैनिकस्य च एकस्य मृत्युः अभवत्। तावत् इस्राएल् देशेन तत्र उक्तं संदिग्धक्षतिस्थितिं समीक्ष्य अस्माभिः आक्रमणम् एतद् विहितम् अस्ति इति। देशस्य विभिन्नराज्येषु प्राइवेट् सत्रीयवर्षाणाम् आरम्भः अभवत्। ऋतुविज्ञानविभागेन कर्णाटक महाराष्ट्रान्ध्रप्रदेशानां केषुचित् क्षेत्रेषु आगामि दिवसेषु दक्षिणपश्चिम प्राइवेट् सत्रस्य अग्रे वर्धनाय अनुमतिर्विहिता अस्ति। गोवा तमिलनाडुराज्ययोः अपि इयमेव स्थितिः तिष्ठेत्। पूर्वोत्तरवर्तिः भारते आगामि दिवसेषु विभिन्नस्थानेषु अपि वर्षाः स्युः। तावद् विभागेन अनुमितं यत् नवदिल्ल्यां वर्षाः सम्भवन्ति। अथ विभागस्य अनुसारं दक्षिणपश्चिम प्राइवेट् सत्रं जून् मासस्य 25 दिनाङ्कात् 30 दिनाङ्कं यावत् नवदिल्ल्याम् अथ समस्ते राष्ट्रीयराजधानीक्षेत्रे सम्भवति। प्रधानमंत्री नरेंद्र मोदी नॉर्वे शत्रुंजय प्रतियोगितायां विजयहेतुना भारतीयाय ग्रैंड मास्टर इति क्रीडोपाधियुताय आर प्रगन्नानन्दा इत्येतदर्थम् अभिनन्दनसन्देशं सामाजिके सञ्चारपटले प्रकाशितवान्। असौ लिखितवान् यत् एतस्यै अद्भुतोपलब्ध्यै प्रगन्नानन्दाय सन्तु शुभकामनाः। इयं यथार्थतः अविश्वसनीयकीर्तिस्तम्भस्वरूपा या तस्य सततम् उत्कृष्टतां प्रदर्शयति। मम शुभाशंसाः सन्तु तस्य भविष्यस्य प्रयासेभ्यः। आयरलैंड इंग्लैंड इत्येतयोः दलयोः विरुद्धम् अथ एशियन गेम्स इत्याख्यायोजनार्थं च आगामिनीभ्यः 20 प्रतियोगिताभ्यः
चयनकर्तृभिः भारतीयं क्रिकेट् दलं घोषितम्। अवधातव्यम् अस्ति यत् क्रिकेट् क्रीडायाः प्रथित-20 विश्वचषकप्रतियोगिताजयात् परं भारतदलस्य प्रथमा श्रृङ्खला आयर्लैण्ड् इंग्लैण्ड् इत्येतयोः दलयोः विरुद्धम् अस्ति। ततः भारतीयं दलम् एशियन् गेम्स् इत्याख्यायोजने अपि क्रीडेत्। तावत् इतः प्रभृति श्रेयस अय्यर इत्यसौ दलस्य नायकत्वनिर्वहणं कुर्यात्, यस्यार्थः सूर्यकुमार यादवः एतस्मिन् क्रमे नायकत्वेन एव न चितः, प्रत्युत क्रीडकत्वेनापि बहिष्कृतः अस्ति। परं क्रिकेट् क्रीडानुरागिभ्यः सुखावहं तथ्यम् एतद् यद् वैभव सूर्यवंशी प्रथमवारं भारतीयदलाय क्रीडिष्यति इति। अवधेयमस्ति यत् सद्यः एव सम्पन्नायाम् IPL इति प्रतियोगितायां वैभव सूर्यवंशी भव्यं प्रदर्शनं विहितवान्, यस्मादसौ सर्वेभ्यः आकर्षणकेन्द्रीभूतः सन् राजते। पंचदशवर्षीयः वैभव सूर्यवंशी भारतीयदले स्वस्थानं समर्ज्य इतिहासं रचितवान्। असौ सचिन तेन्दुलकरात् परं भारतीयदले प्रवेशं प्राप्तुं सर्वेभ्यः अल्पवयस्कः क्रीडकः अस्ति। अवधातव्यं तथ्यमस्ति यत् सचिन तेन्दुलकरः 16 वर्षाणां 5,200 दिवसानां वयसि स्वप्रथमम् अन्ताराष्ट्रियं प्रवेशं प्राप्तवान् आसीत्। आयर्लैण्ड् इंग्लैण्ड् प्रतियोगितायाः प्राग् वैभवः भारत ए इति दलेन सह श्रीलङ्कादेशे त्रिकोणीयां प्रतियोगितां खेलिष्यति। अन्ताराष्टादशवर्षदेशीयस्य पुरुषवर्गस्य हॉकी क्रीडा प्रतियोगितायां भारतीयदलेन विजयश्रीः समर्जिता अस्ति। अन्तिमे निर्णायके च द्वन्द्वे जापान दलं 4-1 इति गोलकाङ्कान्तरालेन भारतं पराजितवत्। आशीष तानीपूर्ति इत्येतेन विशिष्टं गोलकत्रयार्जनं विहितवान्। असौ एव स्पर्धा क्रीडक पुरुष सम्मानेन अपि सभाजितः जातः। तावत् प्रधानमन्त्री मोदिना अपि भृशं शुभकामनाः प्रख्यापिताः। तावत् अन्ताराष्टादशवर्षदेशीयस्य महिलावर्गस्य हॉकी क्रीडा प्रतियोगितायां भारतीयेन दलेन दक्षिणकोरिया दलं 3-0 इति गोलकाङ्कान्तरालेन पराजित्य कांस्यपदकम् अधिगतम्। भारतीया क्रीडिका सन्दीपा कुमारी इत्यसौ स्पर्धा क्रीडिकात्वेन अलङ्कृता अभवत्। प्रियाः वार्तावली समीक्षकाः, भवन्तः संस्कृति संवलितस्य वार्तावली कार्यक्रमस्य प्रसारणं ह्यः सायं 7:30 यथा सौविध्यं दृष्टवन्तः एव स्युः। तावत् एतस्य एव कार्यक्रमस्य पुनः प्रसारणम् अद्य प्रातः 7:00 भवेत् इति स्मारयितुं दर्शयामो वयम् एतत् सद्यस्तनं प्रचारचलच्चित्रम्। स वै पण्डित उच्यते। भारतस्य सांस्कृतिकसम्पत्तेः संरक्षणार्थं प्रशासनम् अस्ति सततं प्रयतमानम्। प्रसन्नता स्यात् मनसि, प्रसन्नतया विना न किञ्चिदपि सिद्ध्यति। तस्मात् अन्तरङ्गेण समाहितेन काव्यम् अवधानिना एवम् अवधानिने एतानि सर्वाण्यपि प्रयोजनकराणि भवन्ति। नमैदं श्रीदक्षिणामूर्तये। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।